सर्वेभ्यः नमस्कारः। साम्प्रतं वयं रघुवंशविषये किञ्चित् जानीमः। संस्कृतजगति अस्मिन् संस्कृतप्रपञ्चे महाकवि कालिदासः अयं बहु प्रतिभावान् भवति। अनन्तरं कविकुलगुरु इति उपाधिना अपि सर्वेरपि सम्बोधयन्ति। तथा च अस्य कवेः एकं प्रसिद्धः श्रूयते। प्रसिद्धिपरकं श्लोकं भवति किं? कालिदासगिरां सारं कालिदास सरस्वती चतुर्मुखोऽथवा साक्षात् विदुर्नान्ये च मादृशाः। नाम महाकवे अस्य कालिदासस्य काव्येषु विद्यमानं यद् गम्भीरतत्त्वं वर्तते तद् एषः एव महाकवि जानीयात् कदाचित्। नाम कालिदासः अथवा विद्यायाः देवी अधिष्ठात्री या अस्ति सरस्वती सा जानीयात्, अथवा सृष्टिः कर्ता ये वर्तते ब्रह्मा सः जानीयात्। अस्माकं नाम अस्मादृशाः ये मन्दबुद्धयः सन्ति ते सर्वेरपि कालिदासस्य काव्यतत्त्वं वयं ज्ञातुं न शक्नुमः। काव्यसंसारे अस्मिन् वाल्मीकिः, व्यासः, भासः, कालिदासः, भवभूतिः इत्ये सर्वेरपि किं जातं? कवयः 2 वा 5 वा महाकवयः भवितुम् अर्हन्ति। परञ्च आनन्दवर्धनाचार्यः सुनिश्चितः अभिप्रायः कृतवान् कि पूर्वकवीनाम् आचार्याणां जन्मकालविषये नाम किमस्ति, तेषु महाकविषु अयमपि महाकवि परिगणितः भवति। वाल्मीकि, व्यासः, भासः, कालिदासः, भवभूतिः इत्येतेव 5 वा 6 एते एव सन्ति। अन्ये महाकवि तादृशाः न भवन्ति इति आनन्दवर्धनाचार्यः उक्तवान्। आनन्दवर्धनः नाम ध्वन्यालोकं रचितवान्। अनन्तरं ध्वनिसम्प्रदायस्य अयं प्रतिष्ठापकः भवति। तत्र किमुक्तं? कालिदासस्य बहु जन्मविषये बहु नाम किमस्ति निश्चितं नास्ति। कालिदासस्य जन्मविषये निश्चितं नास्ति। यथा प्रथमशताब्दीयः वा पञ्चशताब्दीयः, एकादशशताब्दीयः, विभिन्नैः प्रमाणैः अनेकाः वादाः सन्ति। परञ्च अनेन वयं काव्यपरिशीलनं द्वारा वयं ज्ञातुं शक्नुमः। नाम उज्जैनीयदेशीय अयं भवितुम् अर्हति कदाचित्। तत्र महाकालस्य बहुवृत्तान्तः एतैः वर्णितमस्ति। कालिदासस्य कृतयः भवन्ति महाकाव्यद्वयं रघुवंशम्। एकं तु भवति रघुवंशं, द्वितीयं भवति कुमारसम्भवम्। खण्डकाव्यद्वयं भवति। नाम खण्डकाव्यं प्रथमं भवति मेघदूतं, द्वितीयं भवति ऋतुसंहारम्। नाटकत्रयं मालविकाग्निमित्रं, विक्रमोर्वशीयम्, अभिज्ञानशाकुन्तलं च। अभिज्ञानशाकुन्तलं बहु नाम तस्य विषये किम् उक्तमस्ति? नाटकेषु नाम काव्येषु नाटकं रम्यं, तत्र रम्या शकुन्तला, तत्रापि 4थो अङ्को, तत्र श्लोकचतुष्टयम्। एतावत् सः अभिज्ञानशाकुन्तला प्रसिद्धः भवति। अस्य रघुवंशमहाकाव्यस्य वागर्थावयव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति। नाम यथा शब्दः अर्थः च परस्परं सम्मिलितौ भवतः, तथैव अस्य प्रपञ्चस्य जननी जनकौ यौ वर्तते नाम पार्वती परमेश्वरौ, सः कालिदासः ताभ्यां कृते नमस्कारं करोति। अस्मिन् काव्ये कालिदासः रघुवंशचक्रवर्तीनां ये राजानः आसन् तेषां सर्वेषामपि चरित्रवर्णनं कृतवान्। सम्पूर्णकाव्ये नाम किम् 21संख्यकाः महाराजाः सन्ति तेषां सर्वेषां कृतवान्। परञ्च ये 7 चक्रवर्ती सन्ति, शक्रचक्रवर्ती नाम 22तः महाराजानां चरित्रं किं कृतवान्? संक्षिप्तेन कृतवान्। सप्तानामेव सः सम्यक्तया कृतवान्। अनन्तरं दीपशिखा कालिदासः इति अस्य प्रशस्तिः वर्तते। सञ्चारिणी दीपशिखेव रात्रौ यं यं व्यतीताय पतिम्बरा सा, नरेन्द्रमार्गाट्ट इव प्रपेदे विवरणभावं सस भूमिपाल। अनेन प्रकारेण अस्य महाकवि
नाम दीपशिखा कालिदास इति प्रशस्ति ख्यातः कालिदासस्य बहु प्रसिद्धिः वर्तते। अत्र किमस्ति, रघुवंशे किम् उक्तमस्ति, केचन प्रधानविषयाः सन्ति। नाम प्रथमसर्गत्रये प्रथमे द्वितीये तृतीये दिलीपमहाराजस्य महोज्ज्वलनं चरित्रं वर्णनं कृतवान् अस्ति। द्वितीयसर्गे किं कृतवान् अस्ति, दिलीपस्य गोसेवावृत्तान्तं, कथं सः दिलीपः नाम श्रुतेरिवार्थं स्मृतिरन्वगच्छत्, यतः दिलीपः यथा नन्दिनी गच्छति तद्वदेव सः दिलीपः गच्छति, नन्दिनी तिष्ठति चेत् सः तिष्ठति, यदि सः जलं पानं करोति चेत् सः दिलीपः अपि जलपानं करोति। यथा नाम श्रुतेरिवार्थं स्मृतिरन्वगच्छत्, तथा तैः किं कृतम्, अनुसरणं कृतं। चतुर्थे सर्गे किं कृतमस्ति, रघुमहाराजस्य दिग्विजययात्रा वर्णिता अस्ति। अष्टमसर्गे महाराजस्य पत्न्या इन्दुमत्याः मरणेन विलापसन्दर्भः अतीव दयनीयः भवति, तत्र करुणदायकः भवति। नवसर्गात् पञ्चदशसर्गपर्यन्तं सप्तसु सर्गेषु रामायण अनुसारेण श्रीरामस्य सम्यक्तया मङ्गलतया चरित्रवर्णनं कृतवान् अस्ति। एवम् अन्ते नवदशसर्गे किं कृतवान् अस्ति, अग्निवर्णस्य चरित्रं सः सम्यक्तया प्रतिपादितवान्। अनेन प्रकारेण एकसर्गात् नाम प्रथमसर्गात् एकोनविंशतिसर्गपर्यन्तं सः सम्यक्तया प्रतिपादितवान् अस्ति। पुनः अस्य वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरी इति अस्य मङ्गलाचरणं भवति। तथा च अस्य महाकाव्यस्य मल्लिनाथद्वारा सञ्जीवनी इति टीका रचिता, सोऽपि बहु सुव्याख्याता अस्ति।